निरंजन आरंभं करोतु भो। सिमरन जॉइन करोति न जानामि। येनाक्षरक्षमाम्नाय मधिगम्यं महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धात् कौमुदीं विरच्यते। इदानीं वर्णात् ब्रह्मचारिणी इति सूत्रम् अस्माभिः दृष्टं। तदनन्तरं पुष्करादिभ्यो देशे इति सूत्रम्। इति तावत्पर्यन्तम् अभवत् इति मन्ये। पुष्करादिभ्यो देशे इति पुष्करिणी पद्मिनी तत्र वयं एतावत्पर्यन्तं वयं चर्चां कृतवन्तः। तत्र कश्चन एकः किं वदामः तत्र वार्तिकमस्ति। तत्र वार्तिकविषये चर्चा आरब्धा आसीत्। एकं वार्तिकं मया उक्तं। तत्र एकं वार्तिकं मया उक्तं तद्दिने किं बाहूरुपतात् बला बाहु ऊरु पूर्वपदात् बलात् इति वार्तिकं मया उक्तं। तदा बाहुबली ऊरुबली इति शब्दद्वयं तत्र अस्माभिः दृष्टं। तदनन्तरम् अग्रिमं वार्तिकमस्ति सर्वादेश्च सर्वादेः च। सर्वशब्दः सर्व आदिगणः अस्ति। सः सर्वादिगणः अस्ति। सर्वादिगणपठितशब्देभ्यः किं भवति? इनि प्रत्ययः भवति। तस्य इत्यर्थे सर्वादेश्च तदस्य अस्मिन् अस्ति इत्यर्थे सर्वादिगणपठितशब्देभ्यः मत्वर्थे इत्यर्थः। मत्वर्थे सर्वादिगणपठितशब्देभ्यः कः प्रत्ययः भवति? इनि प्रत्ययः भवति। इनि प्रत्ययः भवति इति तस्य अर्थः। इनि इति अवशिष्यते। उदाहरणाय सर्वधनी सर्वबीजी इति उदाहरणद्वयं तत्र दत्तमस्ति। तत्र किं किम् अस्ति? सर्वधनी सर्वबीजी इति उदाहरणद्वयं। तत्र सर्वधनी इत्यस्य किं भवति? सर्वधनी इत्यस्य विवरणं पश्यामः। सर्वधनी इत्युक्ते कः अर्थः भवति? सर्वं धनम् अस्य अस्ति। सर्वं धनम् अस्य अस्ति इति विग्रहवाक्यम्। सर्वं धनम् अस्य अस्ति इति विग्रहवाक्ये सर्वधनशब्दात् इन् प्रत्ययः। सर्वधनशब्दात् इन् प्रत्ययः भवति चेत् सर्वधनिन् इति प्रातिपदिकं भवति। सर्वधनिन् इति प्रातिपदिकं भवति। सर्वधनिन् इति प्रातिपदिकम्।
सर्वधनी इति शब्द प्रातिपदिकं भवति चेत् प्रथमा एकवचने सर्वधनी इति रूपं भवति। सर्वधनी इति रूपम्। एवं सर्वबीजी इति अग्रिमम् उदाहरणम्। सर्वबीजी सर्वबीजम् अस्य अस्ति इति। सभी प्रकार का सर्व प्रकाराणां बीजानि यस्य हस्ते अस्ति सः सर्वबीजम् अस्य अस्ति। सर्वबीजम् अस्य अस्ति इति किं भवति रूपम्? सर्वबीज शब्दात् इन् प्रत्ययः सर्वबीजिन् इति रूपं भवति। सर्वबीजिन् इति रूपं भवति। सर्वबीजी इति प्रथम एकवचनम्। अर्थाच्च असन्निहिते इति अग्रिमं वार्तिकम्। अर्थाच्च असन्निहिते इति। अर्थात् च असन्निहिते इति पदच्छेदः। अर्थात् च असन्निहिते इति तस्य पदच्छेदः भवति। तस्य अर्थः असन्निहिते असन्निहित विषयकात् अर्थशब्दात्। असन्निहित विषयः नाम यस्य हस्ते नास्ति। असन्निहितः अर्थः अस्य इति विग्रहः। असन्निहितार्थः असन्निहितः अर्थः अस्य इति विग्रहः तदार्थी। यद् तस्य हस्ते नास्ति असन्निहित विषयकात् अर्थशब्दात् इनिरेव इत्यर्थः। मनोरमायाम् अस्ति। वार्तिकमिदम् असन्निहितात् अर्थशब्द विषयकात् अर्थशब्दात् इनिरेव इत्यर्थः। अर्थी इति शब्दः तत्र दत्तः। असन्निहितः तत्र कः अर्थः? तत्र अर्थी इत्यस्य तत्र असन्निहितः अर्थः अस्य अस्ति इत्युक्ते यस्य हस्ते धनं नास्ति तेन कारणेन सः धनम् इच्छति, धनं प्रार्थयति इति कृत्वा तस्य अर्थी इति नाम भवति। अर्थी इत्यत्र अर्थः अस्य अस्ति इति अर्थी नास्ति। यदि अर्थमस्ति चेत् सः अर्थी न भवति। अर्थी कदा भवति? अर्थी भवति कदा विपरीतार्थः भवति। यस्य हस्ते नास्ति तदा सः अर्थी भवति। यदा विद्याम् अर्थयति इति विद्यार्थी, धनार्थी, उद्योगार्थी, तत्र सर्वत्र अर्थी इति शब्दः कस्मिन् अर्थे भवति? सः विषयः तस्य हस्ते नास्ति, उद्योगः नास्ति इति कृत्वा उद्योगार्थी, विद्या नास्ति इति विद्यार्थी। तदर्थयति असन्निहितमस्ति तर्हि तस्मिन् अर्थे भवति। यदि सन्निहिते तु अर्थवान् भवति, सः अर्थी न भवति। यदि धनम् अर्थः अस्य अस्ति इति अर्थवान् इति रूपं भवति, न तु अर्थी भवति। यदा धनम् अस्य अस्ति इति धनी इव अर्थः अस्य अस्ति इति अर्थी न भवति। विपरीतार्थः अस्ति तत्र, तस्य अर्थः नास्ति इति कारणेन सः अर्थी अस्ति। असन्निहितः अर्थः अस्य अस्ति इति, असन्निहितः अर्थः अस्य अस्ति इति किं भवति? असन्निहितः अर्थः अस्य अस्ति इति अर्थी इति। सन्निहिते तु अर्थवान् इति। सन्निहिते इति अर्थः अस्ति चेत् अर्थः अस्ति तस्य हस्ते धनवान् इत्यर्थे, विपरीत धनवान् इत्यर्थे अर्थवान् इति मतुप् प्रत्ययः भवति। मतुप् प्रत्ययः भवति। अर्थवान् इत्यत्र मतुप् प्रत्ययः मकारस्य वकारादेशः। अर्थवत् तत्र प्रथम एकवचने अर्थवान् इति रूपम्। तदन्तात् च यदि अर्थशब्दः अन्ते भवति तस्मादपि इनि प्रत्ययः भवति। तदन्तात् च इति तत्र वार्तिकम्।
अर्थशब्दान्तादपि इनिः वक्तव्यः इत्यर्थः। अर्थशब्दान्तादपि इनिः वक्तव्यः मनोरमायामस्ति। अर्थशब्दादपि इनिः वक्तव्यः इति तस्य वार्तिकस्य अर्थः। पूर्ववार्तिके केवलम् अर्थशब्दादि इनि प्रत्ययः भवति इति उक्तमासीत्। अस्मिन् वार्तिके तु अर्थशब्दः यस्य शब्दस्य अन्ते भवति तदन्तात् तस्मादपि इन् प्रत्ययः भवति। यदा उदाहरणाय धान्यार्थी इति उदाहरणं। धान्यार्थी धान्यार्थी इत्युक्ते कः अर्थः? धान्यस्य अर्थः धान्यप्रयोजनं, धान्यस्य अर्थः वा धान्यप्रयोजनम् अस्य अस्ति इत्यर्थे धान्यार्थशब्दात् इनि प्रत्ययः। धान्यस्य प्रयोजनम् अस्य अस्ति अर्थात् सः धान्यम् इच्छति, धान्यम् इच्छति इत्यर्थे धान्यार्थी। धान्यार्थशब्दात् इनि प्रत्ययः। धान्यार्थशब्दात् इनि प्रत्ययः। धान्यार्थशब्दात् इनि प्रत्ययः भवति चेत् धान्यार्थिन् इति प्रातिपदिकं भवति। धान्यार्थिन् इति प्रातिपदिकम्। धान्यार्थिन् इति प्रातिपदिकं। धान्यार्थिन् इति प्रातिपदिकात् प्रथम एकवचने धान्यार्थी इति शब्दः भवति। धान्यार्थी इति शब्दः। हिरण्यार्थी इति अग्रिमम् उदाहरणं। हिरण्यार्थी हिरण्यार्थी इत्यस्य एवमेव हिरण्यं, हिरण्यस्य अर्थः अथवा हिरण्यप्रयोजनम् अस्य अस्ति। हिरण्यस्य अर्थः अथवा हिरण्यप्रयोजनम् अस्य अस्ति इत्यर्थे हिरण्यार्थी इति प्रयोगः। हिरण्यार्थी इति भवति। हिरण्यार्थी हिरण्यार्थिन् इति प्रातिपदिकं भवति। हिरण्यार्थिन् इति प्रातिपदिकं। तदनन्तरं पुनः हिरण्यार्थिन् इति प्रातिपदिकात् प्रथम एकवचने हिरण्यार्थी इति रूपं भवति। बलादिभ्यो मधुपन्यतरस्याम् इति अग्रिमं सूत्रम्। बलादिभ्यो मधुपन्यतरस्याम्। बलादिभ्यः मधुप् अन्यतरस्याम् इति त्रिपदं सूत्रम्। बलादिभ्यः मधुप् अन्यतरस्याम् इति त्रिपदं सूत्रम्। इनिः इति अनुवर्तते, तदस्य अस्ति अस्मिन् इति अनुवर्तते, तदस्य अस्ति अस्मिन् इति अनुवर्तते। अन्य सर्वं पूर्ववत् तद्धिताः ज्ञाप्रातिपदिका प्रत्ययः परश्च इति सर्वं तथा। तत्र एवमस्ति। बलादिभ्यः बलादिगणपठितशब्देभ्यः, बलादिभ्यः इत्युक्ते बलादिगणपठितशब्देभ्यः मतुपर्थे मत्वर्थे मतुप् प्रत्ययः विकल्पेन भवति। मतुप् प्रत्ययः विकल्पेन भवति। पक्षे इनि प्रत्ययः अपि भवति। वैकल्पिकनियमः अन्यतरस्याम् इति अस्ति। मतुप् अन्यतरस्याम् विकल्पेन मतुप् प्रत्ययः भवति। मतुप् अभावपक्षे इनि प्रत्ययः च भवति। इत्युक्ते बलादिगणपठितशब्देभ्यः मतुप् प्रत्ययः अपि भवति, इनि प्रत्ययः च भवति इत्यर्थः। इनि प्रत्ययः च भवति इत्यर्थः। बल उत्साह उद्भास उद्धास शिखा कुल चूड़ा सुल कूल आयाम व्यायाम
उपयाम आरोह अवरोह परिणाह युद्ध इति बलादिगणः। एतेभ्यः शब्देभ्यः इत्यर्थः। उदाहरणाय शब्दद्वयं दत्तं। बलवान् अथवा बली इति शब्दद्वयं। शब्दः उत्साहवान् उत्साही इति द्वितीयः शब्दः। तत्र पश्यतु, बलम् अस्य अस्ति इत्यर्थे, बलम् अस्य अस्ति इत्यर्थे बलम् अस्य अस्ति इत्यर्थे बलशब्दात् मतुप् प्रत्ययः। बलशब्दात् मतुप् प्रत्ययः। बल मतुप् बलमत्। मकारस्य वकारादेशः मादुपधायार् मधुर्वा अयवादिभ्यः इति सूत्रेण तत्र मकारस्य स्थाने वकारादेशः मादुपधायाः इति सूत्रं पश्यतु। मकारस्य स्थाने वकारादेशः, तर्हि बलवत् इति प्रातिपदिकं भवति। बलवत् बलवत् इति प्रातिपदिकं भवति चेत् तस्य प्रथमा एकवचने नुमागमः संयोगान्तस्य लोपः इत्यादिकं भूत्वा बलवान् इति रूपं भवति। प्रथमा एकवचने बलवान्। द्वितीयं रूपं बली इति अस्ति। बली इति इन् प्रत्ययान्तः। मतुप् अभावपक्षे, मतुप् प्रत्यय अभावपक्षे इन् प्रत्ययः भवति। इन् प्रत्ययः भवति चेत् बलशब्दात् इन् प्रत्ययः बलिन् इति भवति। बलिन् इति भवति। बलिन् इति भवति चेत् प्रथमा एकवचने बली इति रूपं भवति। बली इति रूपम्। एवमेव उत्साहवान् इति रूपम्। उत्साहवान् इति अस्ति। उत्साहः अस्य अस्ति। उत्साहः अस्य अस्ति इत्यर्थे उत्साह शब्दात् मतु प्रत्ययः। उत्साहः अस्य अस्ति इत्यर्थे उत्साह शब्दात् मतु प्रत्ययः। उत्साहमत् मादुपधायाः इति सूत्रेण मकारस्य वकारादेशः। उत्साहवत् इति भवति। उत्साहवत् इति भवति चेत् तत्र प्रथमा एकवचने उत्साहवान् इति। उत्साहवान् इति तस्य विवरणं भवति। इति मतु प्रत्ययान्तः। इनि प्रत्यये तु तत्र किं भवति? इनि प्रत्यये तु उत्साहिन् इति प्रातिपदिकं भवति। उत्साहिन् इति प्रातिपदिकं भवति। उत्साहिन् इति प्रातिपदिकं भवति चेत् उत्साही इति प्रथमा एकवचने। उत्साही इति प्रथमा एकवचने। एवमस्ति। तर्हि बलादिभ्यः मधुपन्यतरस्याम् इति सूत्रं तत्र समाप्तं। तत्र अग्रिमं सूत्रमस्ति सप्ज्ञायां मन्माभ्याम् इति अग्रिमं सूत्रम्। सप्ज्ञायां मन्माभ्याम् इति। सप्ज्ञायां मन्माभ्याम् इति अग्रिमं सूत्रम्। ओ सिम्रन्, भवती आगतवती, कथमस्ति? सम्यक् अस्ति वा? भवतीं दृष्ट्वा सम्यक् न भासते। न किञ्चित् लेट् जातम् उत्थानं, तस्मात्। अस्तु। एतद् रेड्मी इति कस्य अस्ति? मन्माभ्याम्।
संज्ञायां मन्माभ्यां संज्ञायां मन्माभ्याम् इति अग्रिमं सूत्रं संज्ञायां मन माभ्यां मन्नन्त शब्दाः मा मान्त शब्दाः मन अन्त शब्दः मा अन्त शब्दः मन्नन्त शब्दः मा अन्त शब्दः इति शब्दद्वयं ताभ्यां मन्माभ्याम् अनुवृत्तिः इनि प्रत्ययः इति इनि अनुवर्तते इनि अनुवर्तते इनि अनुवर्तते तत्र इनि इनि प्रत्ययः भवति इनि प्रत्ययात् तत्र तद्धिता तत्सर्वं यथा पूर्वं तदस्य अस्ति अस्मिन् इति अनन्तरं ज्ञाप्रातिपदिकात् इति सर्वं तदेव न तदस्य अस्मिन् इति संज्ञायामस्ति क्षम्यतां संज्ञायामस्ति अस्तु मन अन्तशब्दात् अनन्तरं पुनः किमस्ति मन अनन्तरं मान्त एतेभ्यः शब्देभ्यः किं भवति मन्नन्तात् मान्तात् च इनिः मत्वर्थे इति सूत्रार्थः सूत्रार्थः कौमुद्यामेव दत्तः अस्ति मन्नन्तात् मन्नन्तात् मान्तात् च मन्नन्तात् मान्तात् च इनिः मत्वर्थे इति अस्ति प्रथमिनी इति उदाहरणं प्रथिमिनी इति उदाहरणं प्रथिमिनी इमनिच् प्रत्ययान्तः प्रथिमिनी प्रथिमन् इति शब्दः प्रथिमन् इति शब्दः प्रध्वादिभ्यः इमनिच् वा वयं पूर्वं पठितवन्तः प्रध्वादिभ्यः इमनिच् वा इति सूत्रेण तत्र इमनिचन्तः शब्दः अस्ति प्रथिमन् इति शब्दः अयं शब्दः मन्नन्तः प्रथिमन् इति शब्दस्य अन्ते मन् इति अस्ति तर्हि तेन कारणेन तत्र एवं नियमः अस्ति वस्तुतः अर्थवद्ग्रहणे नानर्थकस्य इति नियमः अस्ति तदहं पूर्वमेकवारम् उक्तवान् भवन्तः स्मरन्ति अर्थवद्ग्रहणे एतत् इमनिच् इति प्रत्यये अर्थः अस्ति इमनिच् प्रत्ययस्य मन् इति अंशे अर्थः तु नास्ति एतद् वयं तत्रापि दृष्टवन्तः यदा कुत्रचित् सन्धिप्रकरणे वा तत्रापि अस्ति खलु कुत्र अस्ति तत् एक वार्तिकमस्ति खलु तत्र तत्र अस्ति ऊठः ऊठवान् इत्यत्र न भवति ऊठः प्राथुहोढैठेष्येषु इति वार्तिकस्य सन्दर्भे अस्ति तत्र यत्र यत्र अर्थवद्ग्रहणं भवति तत्र अनर्थकस्य ग्रहणं न भवति इमनिच् इति अर्थः पूर्णप्रत्यये अस्ति इमनिच् इत्यस्य मन् इति भागे तु अर्थः नास्ति अर्थः तु पूर्णम् इमनिच् इत्यत्र भवति परन्तु तत्र अपवादः अस्ति कः अपवादः अस्ति अनिनस्मिन् ग्रहणे इति तत्र अन् इन् अस् मन् एतेषां चतुर्णां विषये अन् इन् अस् मिन् तत्र अर्थवद्ग्रहणमपि भवति अनर्थकस्यापि ग्रहणं भवति इति वार्तिकमस्ति मनोरमायां पश्यतु बालमनोरमायां दत्तमस्ति एतत् अहम् एतत् पूर्वम् एतस्य विवरणम् एकवारं कृतवान् अस्मि इति अहं सम्यक् स्मरामि अनन्तरं ये MA कृतवन्तः ते जानन्ति व्याकरणं ते परिभाषेन्दुशेखरे एतां परिभाषां पठितवन्तः अर्थवद्ग्रहणे अनानर्थकस्य इति परिभाषा अनन्तरम् एषा परिभाषा भवति किम् अनिनस्मिन् इति तत्र पश्यतु अनिनस्मिन् इति अनिनस्मिन् इत्युक्ते अनिनस्मिन् ग्रहणे अर्थ न अर्थवदा न अनर्थकस्य च इति तत्र नियमः अस्ति तत्र तेन कारणेन तत्र एवं न चिन्तयति अर्थात् तत्र अनिनस्मिन् ग्रहणानि अर्थवता च अनर्थकेन तदन्तविधिं प्रयोजयन्ति इति वार्तिकम् क्षम्यतां परिभाषा किमस्ति अनिनस्मिन् ग्रहणानि अर्थवता च अनर्थकेनापि तदन्तविधिं प्रयोजयन्ति इति परिभाषा अस्ति
तस्याः परिभाषायाः आधारेण अत्र मन् प्रत्ययान्तस्यापि ग्रहणं भवति। अत्र वस्तुतः मन् इति अनर्थकमस्ति, इमनिच् इति प्रत्ययः मन् इति अनर्थकमस्ति। तथापि एतस्याः परिभाषायाः बलेन, तस्याः परिभाषायाः अनिनस्मन् ग्रहणान्यर्थवता च अनर्थकेन च अनर्थकेनापि तदन्तविधिं प्रयोजयन्ति इति वार्तिके इति परिभाषया एतस्यापि ग्रहणं भवति। तर्हि प्रथिमन् इति शब्दात् इनि प्रत्ययः भवति। प्रथिमन् इति शब्दः, प्रथिमन् इति प्रतिमा विद्यते अस्याः, अर्थात् विस्तृता इत्यर्थे शब्दः। प्रतिमा विद्यते अस्याः इति किंचित विस्तृता स्थूला इत्याद्यर्थे प्रथिमिनी इति शब्दः। प्रतिमा विद्यते अस्याः इति प्रथिमन् इति शब्दात् इनि प्रत्ययः। तर्हि प्रथिम इन् टिलोपः भवति, तत्र टिलोपः भवति। प्रथिमन् इत्यस्य टिलोपः भवति चेत् प्रथिम इन्, प्रथिमिन् प्रथिमिन् इति भवति। स्त्रीलिङ्गे ङीप् प्रत्ययः, ङीप् प्रत्ययः। तर्हि प्रथिमिन इ प्रथिमिनी इति शब्दः भवति। प्रथिमिनी इति शब्दः भवति। प्रथिमिनी इति शब्दः। तद् पुनः अन्यत् सर्वं यथा पूर्वं तत्र प्रथम एकवचने प्रथिमिनी इति शब्दः। दाम विद्यते अस्याः इति दामिनी। दामिनी इत्युक्ते विद्युल्लता। दामिनी इत्युक्ते विद्युल्लता। दाम, दाम इत्युक्ते बिज्ली। दाम अस्य अस्ति इति दामिनी। दामिनी इत्युक्ते विद्युल्लता, लैट्निंग इत्यर्थः दामिनी। दामन् इति शब्दः, दामन् इति शब्दात्, दामन् शब्दात् इनौ इनि प्रत्ययः टिलोपः, दाम इन् दामिन्, ङीप् दामिनी, सुप्रत्यये लोपे दामिनी इति प्रथम एकवचनं रूपम्। प्रथम एकवचनं रूपम्। इति मन् प्रत्ययस्य उदाहरणं, मन् प्रत्ययान्तस्य उदाहरणद्वयम् उक्तम्। मा इत्यस्य उदाहरणमस्ति होमिनी, सोमिनी इति उदाहरणद्वयम्। होमः इति मकारान्तशब्दः, होम इति मकारान्तशब्दः। होमः विद्यते अस्याः इति होमन् इति शब्दः अस्ति। होम इति शब्दात् इनि प्रत्ययः, मान्तशब्दः। होम इति मान्त। होम शब्दात् सोम शब्दात् च इन् प्रत्ययः। होम शब्दात् सोम शब्दात्। होमः अस्य अस्ति इति, होमः विद्यते अस्याः अथवा सोमः विद्यते अस्याः इत्यर्थे होमिनी इति एकं रूपं, सोमिनी इति अपरं रूपं। होम इनि अकार अन्त्यवर्णस्य लोपः, होम इनि होमिन् इति शब्दः प्रथम एकवचनिप्, तर्हि होमिनी इति भवति। एवमेव सोमयज्ञं या करोति, सोमः विद्यते अस्याः इति, सोमयज्ञं या करोति इत्यर्थे सोमः विद्यते अस्याः इत्यर्थे सोम शब्दादपि इन्, सोमिन् इति भवति। सोमिन् इति भवति। सोमिन् इति भवति चेत् तत्र ङीप् सोमिनी इति रूपं भवति।
संज्ञायां किम् इति प्रश्नः प्रत्युदाहरणम् अत्र एतत् सर्वं नामार्थे अस्ति संज्ञार्थे अस्ति संज्ञायाम् इति नियमः किमर्थं कृतः यदि अस्य अस्ति इत्यर्थे चेत् सोमवान् इति भवति पश्यतु अत्र सर्वत्र यदि सोम अस्य अस्ति इति सोमवान् होम अस्य अस्ति इति होमवान् इति भवति संज्ञा न भवति तत्र तत्र वस्तुतः अस्य अस्ति इत्यर्थे भवति तर्हि प्रत्युदाहरणं तत्र अस्ति संज्ञायाम् इति निवेशः किमर्थं तर्हि संज्ञातिरिक्तस्थलेषु इनि इति प्रत्ययः न भवति तत्र तु मतुप् प्रत्ययः भवति सोमवान् सोमरसयुक्तः इत्यर्थे सोमवान् इत्यर्थः तत्र सोमशब्दात् मतुप् प्रत्ययः भवति मत् सोममत् मकारस्य वकारादेशः सोमवत् प्रथम एकवचने सोमवान् इति रूपं भवति तत्र कंशभ्यां वभयुस्तीतु तयसः इति अग्रिमं कंशभ्यां कंशभ्यां कं शम इति मान्तौ कम इति शब्दः उदकपर्यायवाची सुखपर्यायवाची शम इति सुखपर्यायवाची इति शम इति वयं वदामः न शम भवतु इत्यादि शम नाम सुखम इत्यर्थः कम नाम जलम इत्यपि अर्थः अस्ति सुखम इत्यपि अर्थः अस्ति एतेभ्यः आभ्य सप्त प्रत्ययाः भवन्ति सप्त प्रत्ययाः भवन्ति एताभ्यः किं किं भवति व भ युस् ति तु त यस् इति येषां सप्तानां द्वन्द्वात् प्रथमा बहुवचनमस्ति व भ युस् ति तु त यसः इति तद् सप्त प्रत्ययानां द्वन्द्वसमासः के प्रत्ययाः व भ युस् ति तु त यस् इति सप्त प्रत्ययाः तत्र भवन्ति सप्त प्रत्ययाः स्युः इत्यर्थः आभ्यां सप्त प्रत्ययाः स्युः कंशभ्यां युस् यसोः सकारः पदत्वार्थः पदत्वं भवति चेत् भसज्ञा न भवति तत्र तसौ मत्वर्थे इति भवन्तः जानन्ति तसौ मत्वर्थे युस् इत्यत्र सकारः अस्ति यस् इत्यत्र सकारः अस्ति तेन कारणेन तत्र तसौ मत्वर्थे इति सूत्रेण तस्य पदसंज्ञा भवति पदसंज्ञा भवति चेत् भसज्ञा न भवति भसज्ञा न भवति चेत् अन्तिमवर्णस्य लोपः न भवति यस्य इति च इति तस्य प्रवृत्तिः न भवति इति तत्र तस्य लाभः इदानीम् एकैकं पश्यामः तत्र भिन्नभिन्नरूपाणि भवन्ति कंशभ्याम् इति तत्र प्रथमं रूपं किमस्ति कंवः कम् इति शब्दः कम् इति शब्दात् किमस्ति कम् अस्य अस्ति इति तदस्य सुखमस्य अस्ति इति अथवा जलम् अस्य अस्ति इति अर्थे कम् शब्दात् किं भवति कम् शब्दात् व भवति चेत् कम् प्रथम प्रत्ययः व तर्हि प्रथमः प्रत्ययः भवति कम् व तत्र किम् इति कम् भवति मोनुस्वारः इति सूत्रेण तत्र अनुस्वारः भवति अनुस्वारः भवति चेत् कम् वः इति रूपं भवति कम् वः कम् व इति प्रातिपदिकं भवति कम् व इति प्रातिपदिके सति प्रथम एकवचने कम् वः इति रूपं भवति इति प्रथमः प्रत्ययः द्वितीयः प्रत्ययः कः अस्ति भ एवमेवं समानं भवति कम् भ मकारस्य अनुस्वारः भवति कम्भः इति भवति कम् युस्
युस् भवति चेत् तत्र पदसंज्ञा भवति कम युस् इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः भवति, सुप्रत्ययस्य हल्ङ्याति लोपः भवति। युस् इत्यत्रत्य सकारस्य रुत्वे विसर्गे कम युः इति रूपं भवति। कम युः इति रूपं भवति। तत्र कम युः इत्यत्र एतत् सर्वं भवति, अनुस्वारस्य परसवर्णः इति तत्र भवति। तेन कारणेन तत्र यकारस्य द्वित्वं तत्र दृश्यते। तत्र किं भवति, कम युः इत्यत्र मूलस्वारः इति, अनन्तरम् अनुस्वारस्य ययि परसवर्णः भवति चेत् कम यः, तत्र कम युः इत्यादि रूपाणि तत्र डबल यकारः भवति। तत्र एवं रूपे भेदः अस्ति। अस्तु, अनन्तरं किमस्ति, तत्र युस् भवति चेत् तदनन्तरं तृतीयं, तदनन्तरं ति, व भ युस् ति, ति भवति चेत् कन्ति इति रूपं भवति। अनुस्वारः, अनुस्वारस्य परसवर्णः, अनुस्वारस्य ययि परसवर्णः इति परसवर्णः भवति चेत् नकारः भवति कन्तिः इति रूपं भवति। कन्तिः इति रूपं भवति। तत्ति कन्तिः इति रूपं भवति। कन्तिः। तदनन्तरं पुनः तु प्रत्ययः भवति चेत् कन्तुः इति रूपं भवति। तु प्रत्ययः कम इति, त इति, कम इति, तु इति, कम तु। तत्रापि एवम् अनुस्वारस्य ययि परसवर्णः इति कन्तुः इति रूपं भवति। तदनन्तरं ता भवति चेत् कम्तः इति रूपं भवति। यस् भवति चेत् कम्यः इति रूपं भवति। विशेषतया वक्तव्यं नास्ति भवन्तः। यस्, कम यस् इति प्रातिपदिकं भवति। कम यस् इति प्रातिपदिकं भवति चेत् कम्यः इति रूपं भवति। तर्हि आहत्य सप्तरूपाणि भवन्ति कम् इति शब्दात्। कम्वः, कम्भः, कम्युः, कम्तिः, कन्तुः, कन्तः, कम्यः इति एतावन्ति रूपाणि भवन्ति कम् अस्य अस्ति इत्यर्थे। एवमेवं शम् अस्य अस्ति इति, कम् अस्य अस्ति इति अभवत्, शम् अस्य अस्ति इत्यर्थे एवमेव सप्तरूपाणि तस्यापि भवन्ति। शम्वः, शम्भः, शम्युः, शम्तिः, शम्तुः, शम्यः इति सप्तरूपाणि भवन्ति। शम्वः, शम्भः, शम्युः, शम्तिः, शम्तुः, शम्यः। अनुस्वारस्य वैकल्पिकः परसवर्णः। तत्र अनुस्वारः भवति खलु, अनुस्वारस्य ययि परसवर्णः इति, तत्र अनुस्वारस्य वैकल्पिकः अस्ति परसवर्णः। वकार यकार परस्य अनुनासिकौ वयौ भवन्तः जानन्ति, सन्ति नियमाः। तत्र विशेषतया वक्तव्यं किमपि नास्ति। तुन्ति वलि वटेर्भः इति अग्रिमं सूत्रम्। तुन्ति वलि वटेर्भः, तुन्ति वलि वटेर्भः। तुन्ति वलि वटेर्भः, वृद्धा नाभिः तुन्तिः। तुन्ति नाम महदुदरं, वृद्धा नाभि, नाभि प्रदेशः इत्युक्ते पेटु। यस्य उदरं बृहदस्ति, बृहदाकारः भवति, वृद्धा नाभिः इति तुन्तिः इति शब्दः। तर्हि सूत्रार्थः कः? सूत्रार्थः तुन्ति वलि वटि एभ्यः मत्वर्थे भप् प्रत्ययः स्यात् इति सूत्रार्थः। भप् प्रत्ययः तदस्य अस्ति अस्मिन् इति अनुवर्तते।
तदस्य अस्ति अस्मिन् इति अनुवर्तते। तर्हि तत्र तुन्ति वलि वटेः फ। तर्हि तस्य उदाहरणं तुन्तिः इति उदाहरणमस्ति। तुन्तिः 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 इति शब्दः। तत्र आचार्यः तत्र एतद् वदति किं मूर्धन्योपधम् अस्ति इति तत्र एवं माधवाचार्यस्य पक्षे तुन् तुन् तत्र एवमस्ति। तुन्दी इति न तुण्डि तुण्डि इति शब्दः अस्ति इति वदति। तुण्डि तदेव मूर्धन्योपधोऽयम् इति माधवः। तुण तुण नकारस्य स्थाने नकारः भवति मूर्धन्यः न ऋटुरषाणां मूर्धा मूर्धन्योपधः अस्ति इति। मूर्धन्योपधः अस्ति इति तुन्तशब्दस्य नकार दकार पूर्वं नकारस्य स्थाने नकारः अस्ति। तुण् तस्य उच्चारणं कठिनं भवति। तुण् तुण् तुण्डिभः इति रूपं भवति। तुण्डिभः तुन्दिभः इति न भवति इति माधवाचार्यस्य मतम्। तर्हि तुन्तशब्दात् तुन्दिः अस्य अस्ति इति तुन्दिशब्दः तुन्दिशब्दात् भा तुन्दिभा। वलयः अस्य अस्ति इति वलिभः। वलयः अस्य अस्ति इति वलिभः। तत्र अयं शब्दः पामादिगणे अपि पठितः शब्दः अस्ति। पामादिगणे पठितः शब्दः अस्ति इति वलि वटि इत्यादि शब्दाः तत्र न प्रत्ययः अपि भवितुमर्हति। तेन कारणेन वलिभः इव वलिनः इत्यपि रूपमस्ति। वलिभः इव वलिनः इत्यपि रूपमस्ति। तदेव तत्र दत्तमस्ति पामादित्वात् वलिनोऽपि। पामादिगणे अयं शब्दः पठितः अस्ति। पामादिगणे पाठः अभवत् इति कृत्वा न प्रत्ययः भवति चेत् वलिनः इत्यपि रूपं भवति। वलिनः इत्यपि रूपं भवति। तर्हि वलिनः इति। वटिभः वटिभः इत्युक्ते वटिः अस्य अस्ति इति। वटी नाम मोदकम् इत्यर्थः। वटी वटकं मोदकम् इत्याद्यर्थः। वटी अस्य अस्ति इति वटिभः। वटिभः वटकं भवति। वट वट इति वदति खलु। वट इति वयं वट इति संस्कृतशब्दः। यदा मेन्दुवडा इत्यादिकं भवन्तः वदन्ति तद् वस्तुतः वट इति मूलशब्दः। वट इति संस्कृतशब्दः। तस्मात् निष्पन्नः शब्दः। साम्बार् वडा इत्यादिकं वदति। परन्तु डकारः इत्युच्यते साम्बार् वडा इति। वस्तुतः ट अस्ति वट अस्ति। तद् उच्चारणदोषः। वटकं वर्तुलाकारं भवति यत् तद् वटं भवति। आयुर्वेदे अस्ति खलु वटकम् इति। आयुर्वेदे वटकादिकं भवति। वर्तुलाकारे यत् करोति तद् वटकम् इत्युच्यते। वटि इति मोदकम् इत्यर्थः। वटि वटिभः। वटिः अस्य अस्ति। मोदकम् अस्य अस्ति। वर्गकाले चायम् इत्यादिकं प्राप्नोमि। गृहे अस्मि चेत् लाभः महान् लाभः। शाही जीवनं नयामि इदानीं। सर्वं समये पुरतः आगच्छति। अस्तु। पामादित्वात् वलिनोऽपि इति अभवत्। तदपि अभवत्। इदानीम् अग्रिमम् एतस्मिन् प्रकरणे अन्तिमं सूत्रम् अहं शुभमोर्युस् इति। अहं शुभमोर्युस्। अहं
इति मान्तम् अव्ययम् अहंकारे अर्थे अहम् इति अहंकारार्थक मान्तम् अव्ययमस्ति अहमावां वयम् इति अहं न अहमावां वयम् इत्यत्रत्य अहम् इति नास्ति अत्र अहम् इति कश्चन मान्तम् अव्ययम् अर्थः अहंकारः शुभम् इति शुभं शुभे अर्थे भवति तर्हि तदस्य अस्ति अस्मिन् इति अनुवर्तते तदस्य अस्ति अस्मिन् तदस्य अस्ति अस्मिन् इति तत्र तद्धिताः इत्यादिकं भवति तर्हि एतयोः द्वयोः किं भवति अहं युः शुभं युः इत्यत्र सुप्लुकमाशङ्क्य आह अहम् इति अहमिति मान्तमव्ययम् अहङ्कारे अस्तु तर्हि अहं शब्दात् शुभं शब्दात् मत्वर्थे युस् प्रत्ययः भवति इत्यर्थः युस् प्रत्ययः भवति अहंकारी इत्यर्थे अहं युः इति शब्दः अहम् अस्य अस्ति अहम् अस्य अस्ति इत्युक्ते अहं नाम अहंकारः अहंकारः अस्य अस्ति इति अहं युः अहम् अस्य अस्ति इत्यर्थे अहं युः इति अहं युः इति शब्दः अहंकारवान् इत्यपि भवति अहंकारवान् इत्यर्थः अहं युः इत्युक्ते अहंकारवान् इत्यर्थः शुभं युः शुभं युः शुभम् अस्य अस्ति इत्यर्थे शुभं युः शुभान्वितः इत्यर्थः शुभान्वितः इत्यर्थः शुभान्वितः इत्यर्थः इति तद्धिते पंचमाध्यायस्य द्वितीयपादे मत्वर्थीय प्रकरणं समाप्तम् इदानीं पंचमाध्यायस्य द्वितीयपादः अत्र समाप्तः पंचमाध्यायस्य तृतीयपादेन सह प्राग्दिशीय प्रकरणम् इति प्रकरणम् आरभते अथ तद्धिते तृतीये पादे प्राग्दिशीय प्रकरणम् इति इदानीं पंचमाध्यायस्य पादद्वयम् अस्माभिः इदानीं द्रष्टव्यमस्ति तृतीयपादः चतुर्थपादः च परन्तु सूत्रसङ्ख्या तावदधिका नास्ति न्यूना अस्ति स्वार्थिकप्रकरणम् इति अन्तिमप्रकरणं भवति तावत्पर्यन्तं गन्तव्यम् सामान्यतः अस्मिन् मासे वयं समापयितुं शक्नुमः अक्टोबर् मासस्य अन्तपर्यन्तम् अन्यथा नवम्बर् मासस्य प्रथमे सप्ताहे इदं यज्ञं समाप्तं भवति भवन्तः बहु मिस् कुर्युः इदानीं 6:30 भवतां स्वभावः जातः प्रतिदिनम् इति प्रातःकाले इदानीम् एतस्य नशा भवति 6:30 व्याकरणं न शृणोति चेत् दिने कापि न्यूनता भासेत किमपि न्यूनं जातमिव भवति जीवने यद्य किमपि एतत् एका नशा अस्ति पठितुः पाठयितुः च नशा भवति ममापि अस्ति ममापि एतत् न भवति चेत् ह्यः अहं न पाठितवान् व्याकरणम् इति कृत्वा प्रातःकाले मम बहु अनारोग्यम् अभवत् यदा तद्भवति तेन कारणेन एतत् समाप्य सत्वरम् अग्रिमप्रकरणस्य आरम्भः करणीयः अग्रिमप्रकरणम् अहं किञ्चित् विपुलाकारेण करोमि अन्यान् अपि योजयामि तत्र किञ्चित् अस्तु प्राग्दिशो विभक्तिः इति अग्रिमं सूत्रम् प्राग्दिशो विभक्तिः तत्र एतस्य अधिकारः नवीनपादस्य आरम्भः
नवीनपादस्य आरम्भः इति कृत्वा प्राग्दिशः अर्थात् एतस्य अधिकारः कियत्पर्यन्तं विभक्त्यर्थः भवति। अत्र भवन्तः जानन्ति यदा पञ्चम्यास्तस् इत्यादिकं भवति खलु, अतः इतः इत्यादि शब्दाः, अत्र तत्र इत्यादि शब्दाः सप्तम्यर्थे त्रल् इति विभक्त्यर्थः प्रत्ययाः भवन्ति, ते सर्वे अत्र भवन्ति, अस्मिन् प्रकरणे भवन्ति। ते अपि वयं जानीमः, अत्र इतः इति जनाः न वदन्ति, अत्रतः इत्यादि प्रयोगं कुर्वन्ति। अत्रतः इत्यादि प्रयोगः शुद्धः नास्ति, इतः इति वक्तव्यम्। अत्र इति सत्यं, परन्तु यहाँ से, अत्र इत्युक्ते यहाँ इत्यर्थः। जनाः किं कुर्वन्ति, यहाँ से इत्यर्थे अत्र प्लस् तः, अत्रतः इति प्रयोगं कुर्वन्ति। शुद्ध तत्रतः, ततः इति प्रयोक्तव्यं, ततः इति वक्तव्यं, तत्रतः इति वदति। तस्य सर्वं कारणं प्राग्दिशीय प्रकरणस्य पठनस्य अभावः। तर्हि भवन्तः अग्रे एवं न वदेयुः, ततः इति ततः इति वक्तव्यम्, इतः इत्यस्य इतः इत्येव वक्तव्यं भवति। अस्तु, प्राग्दिशः विभक्तिः इति तत्र प्राग्दिशीय प्रकरणस्य आरम्भः। प्राग्दिशीय प्रकरणे प्राग्दिशो विभक्तिः इति, प्राग्दिशो विभक्तिः इति दिक्शब्देन तद्घटितं सूत्रं विवक्षितं। दिक्शब्दः तद्घटितसूत्रस्य विवरणम् अस्ति। तद्घटितसूत्रं नाम दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यः दिग्देशकालेषु अस्तातिः इति सूत्रम्। 5.3.27 इति सूत्रम्। तावत्पर्यन्तम् इति प्राग्दिशः इत्युक्ते, दिशः इत्यस्य दिक् दिशेभ्यः सप्तमी पंचमी प्रथमाभ्यः दिग्देशकालेषु अस्तातिः इति अग्रिमं सूत्रम्। प्रागिवीय प्रकरणम् इति प्रकरणमस्ति। प्रागिवीय प्रकरणम् इति तस्य प्रथमं सूत्रं पश्यतु। दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यः दिग्देशकालेषु अस्तातिः इति अस्ताति प्रत्ययविधायकं सूत्रमस्ति तत्र। तावत्पर्यन्तं 5.3.27 इत्युक्ते 5.3.26 पर्यन्तं, 5.6.26 पर्यन्तं किं भवति तत्र, तत्र किमश्च 25 पर्यन्तं किमश्च इति सूत्रपर्यन्तम् अयम् अधिकारः। दिक्शब्देभ्यः इत्यतः प्राक् वक्ष्यमाणाः प्रत्ययाः विभक्तिसंज्ञाः स्युः। संज्ञाविधायकं सूत्रं, संज्ञासूत्रमस्ति। अर्थात् तावत्पर्यन्तं ये प्रत्ययाः विधीयन्ते तेषां विभक्तिसंज्ञा भवति। विभक्तिसंज्ञा वस्तुतः सुऔज सम्औज स्ताभ्याभ्यस् इत्यादीनां विभक्तिसंज्ञा अस्ति। तद्विहाय अत्र ये प्रत्ययाः भवन्ति तेभ्यः अपि किं भवति, विभक्तिसंज्ञाः भवन्ति। विभक्तिसंज्ञा भवति चेत् कः लाभः, अत्र सकारं तवर्गम् इत्यादि प्रत्ययाः भवन्ति चेत् इत् न भवति, अत्र इत् न भवति। न विभक्तौ तुस्माः इति अप्लिकेबल भवति। अत्र न विभक्तौ तुस्माः इति भवति खलु, न विभक्तौ तुस्माः। यदि अन्ते तवर्गः भवति, अन्यथा सकारः भवति, मकारः भवति, तर्हि तस्य लोपः न भवति। अत्र विभक्तिसंज्ञायाः लाभः सः अत्र न विभक्तौ तुस्माः इति भवति। तत्र एते प्रत्ययाः स्वार्थिकाः प्रत्ययाः, एतस्य भिन्नार्थः नास्ति। स्वार्थिकाः प्रत्ययाः अर्थात् तत्र विशेषतः प्रत्ययः एतस्मिन् अर्थे भवति इति नास्ति। विभक्तिसंज्ञाः भवन्ति, विभक्त्यर्थः तु भवति, प्रत्ययस्य विशेषार्थः नास्ति। अतः स्वार्थिकाः प्रत्ययाः, एते प्रत्ययाः स्वार्थिकाः। समर्थानाम् इति, समर्थानां प्रथमाद् वा इति तत्र विषयः अस्ति, तद् निवृत्तं, तस्य अप्लिकेशन् नास्ति। अत्र समर्थानां प्रथमाद् वा इति निवृत्तं, तत्र अस्य न, केवलं वा इति तु अनुवर्तते एव, वा इति अनुवर्तते, वा पदस्य अनुवृत्ति। विभक्त्यर्थः अस्ति खलु, तत्र स्वार्थिकप्रत्ययाः भवन्ति। तत्र अर्थात् अत्र ये प्रत्ययाः भवन्ति तेषां प्रत्ययानां विषये पाणिनिना अर्थनिर्देशः न कृतः। तेन कारणेन एते स्वार्थिकाः प्रत्ययाः, प्रकृत्यर्थः एव भवति।
अर्थात् प्रकृत्यर्थाः नाम विभक्तीनाम् अर्थः तेषामेव समर्थ तत्र भवति। तेन कारणेन समर्थविभक्ति तस्य आवश्यकता पुनः न भवति। समर्थानां प्रथमाद्वा इति पुनः आवश्यकता नास्ति, कारणं तत्र विभक्तिरेव भवति खलु। तर्हि पुनः एतस्य आवश्यकता नास्ति इति कृत्वा समर्थानाम् इत्यस्य अनुवृत्तिः नास्ति, अत्र प्रथमाद् इति अनुवृत्तिः नास्ति। वा इति अस्ति, वैकल्पिकमस्ति। यदि इच्छति कर्तुं शक्नोति, न इच्छति चेत् यथापूर्वं कर्तुं शक्यते। एवं बलेन करणीयम् इति तु नास्ति। वा इति तु अनुवर्तते, वा इति तु अनुवर्तते एव इति उक्तम्। वा इति तु अनुवर्तते एव इति। तत्र एकम् अधिकारसूत्रमपि अस्ति, तदपि दृष्ट्वा वयम् अत्र तिष्ठामः। किं सर्वनाम बहुभ्यो किमस्ति? किं सर्वनाम बहुभ्यः कः शब्दः अस्ति? अद्यादि राइट अद्वादिभ्यः द्वाभ्याम् इति अद्वादिभ्यः अद्वादिभ्यः द्वि आदिभ्यः इति द्व्यादिभ्यः सूत्रमस्ति। किं सर्वनाम बहुभ्यः अद्व्यादिभ्यः इति पदच्छेदः। किं सर्वनाम बहुभ्यः अद्व्यादिभ्यः इति प्राग्दिशः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च अधिकारसूत्रमस्ति। तत्र एवमस्ति, प्राग्दिशः इति अनुवर्तते। दिक्शब्देभ्यः इति पूर्वपर्यन्तम् इत्यर्थः। दिक्शब्देभ्यः इति तावत्पर्यन्तं, दिक्शब्देभ्यः इति सूत्रपर्यन्तम् इति ये प्रत्ययाः विधीयन्ते ते द्वि इत्यादि शब्दान् त्यक्त्वा, द्वि आदि शब्दान् त्यक्त्वा केवलं किम् अनन्तरं सर्वनाम शब्दाः अनन्तरं बहु एतेभ्यः शब्देभ्यः प्रत्ययाः भवन्ति इत्यर्थः। किम् इति शब्दात् प्रत्ययाः भवन्ति, अर्थात् अयं एते प्रत्ययाः दिक्शब्देभ्यः इति अधिकारः तावत्पर्यन्तं, ततः पूर्वतरं पर्यन्तं ये प्रत्ययाः भवन्ति ते प्रत्ययाः केभ्यः शब्देभ्यः भवति? एकं तु किम् इति शब्दात् भवति, सर्वनाम शब्दात् भवति, बहु शब्दात् भवति। द्वि अनन्तरशब्दाः तत्र सर्वनामगणे भवन्ति, तान् त्यक्त्वा, तान् शब्दान् त्यक्त्वा, कारण सर्वनामगणे द्वि आदि शब्दाः अपि उक्ताः सन्ति, तान् शब्दान् त्यक्त्वा केवलं सर्वनाम शब्दः, केवल पूर्ण सर्वनाम इति वदति चेत् द्वि अपि भवति स्म, तस्मादेव तत्र द्वि इत्यादि त्यक्त्वा सर्वनाम इति उक्तम्। किं शब्दः द्व्यादि अन्तर्गतमस्ति, तदापि तस्य निषेधः अस्ति। अर्थात् तत्र किं शब्दस्य तेन कारणेन पृथक् निर्देशः कृतः। सर्वनाम संज्ञा सर्वादीनि सर्वनामानि इति तत्र पश्यन्तु भवन्तः, तदा एतत् सर्वम् अवगन्तुं शक्यते। तर्हि के शब्दाः किं शब्दात् भवति? सर्वनाम शब्देभ्यः भवति, परन्तु द्वि आदि तान् त्यक्त्वा अनन्तरं बहु शब्दात् भवति। एतेभ्यः शब्देभ्यः किं भवति? इदानीं प्राग्दिशपर्यन्तं ये प्रत्ययाः भवन्ति ते प्रत्ययाः एतेभ्यः शब्देभ्यः भवन्ति इत्यर्थः। तत्र के शब्दाः पुनरेकवारं पश्यामः। तत्र किम् इति शब्दः सर्वनाम शब्दः, किमः सर्वनाम्नः बहुशब्दात् च प्राग्दिशो अधिक्रियते इति सूत्रस्य अर्थः। किं शब्दः किमः सर्वनाम्नः बहुशब्दात् च इति प्राग्दिशो अधिक्रियते इति तस्य आशयः। तावदेव अस्ति। इदानीम् अधिकारः एवं द्वित्रिसूत्राणि अग्रेपि भवन्ति, तदनन्तरमेव प्रक्रिया भवति। इदानीं वयं पश्यामि अत्र तिष्ठ